अथ श्रीमद्भगवत गीता ध्यानम् मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वंदे परमानन्दमाधवं। अथ चतुर्दशोऽध्यायः श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गतः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागतः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम् संभवः सर्वभूतानां ततो भवति भारतम् सर्वयोनिषु कौन्तेयं मूर्तयः संभवन्ति अहम् तासं ब्रह्म महद्योनिः अहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणः प्रकृतिसंभवः निबध्नन्ति महाबाहो देहि देहि नमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसंगेन बध्नाति ज्ञानसंगेन चानघम् रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेयं कर्मसङ्गेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनाम् प्रमादालस्य निद्राभिः तन्निबध्नाति भारतम् सत्त्वं सुखे संजयति रजः कर्माणि भारतम् ज्ञानमावृत्य तु तमः प्रमादे संजयत्युतम् रजस्तमश्चाभिभूयं सत्त्वं भवति भारतम् रजः सत्त्वं तमश्चैवं तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृधं सत्त्वमित्युतम् लोभः प्रवृत्तिरारम्भः कर्मणाम् असमः स्पृहा रजस्यैतानि जायन्ते विवृद्धि भरतर्षभम् अप्रकाशो प्रवृतिश्च प्रमादो मोह एव च तमस्यैतानि जायन्ते विवृद्धि कुरु नन्दनम् यदा सत्त्वे प्रवृद्धेतु प्रलयं याति देहभृत् तदो तमविदं लोकान्
अमलान् प्रतिपद्यते रजसी प्रलयं गत्वा कर्म संगीषु जायते तथा प्रलीनस्तमसी मूढ़योनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखं अज्ञानं तमसः फलं सत्वात् संजायते ज्ञानं रजसो लोभैव च प्रमादामोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्थां मध्ये तिष्ठन्ति राजसां जघन्यगुणवृत्तिस्थां अधो गच्छन्ति तामसां नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मदभावं सोधिगच्छति गुणनेतानतीत्यत्रीन् देहि देह समुद्भवान् जन्म मृत्यु जरा दुःखैं विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणानेतान् अतितो भवति प्रभो किमाचारः कथं चैतां स्त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रभृतिं च मोहमेव च पाण्डवं न द्वेष्टि संप्रवृत्तानि न निवृत्तानि कांक्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येवं योऽवतिष्ठति नेङ्गतिं समदुःखसुखः स्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रियाप्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः अथ माहात्म्यम् एकं शास्त्रं देवकीपुत्रगीतम् एको देवो देवकीपुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा
ओम शांति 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 हरि ओम।